विघ्नोपशान्ते कौसल्या सुप्रजा नाम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरसाद्धूला कर्तव्यं दैवमान्तिकम् उत्तिष्ठ उत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमला कान्ता त्रैलोक्यं मङ्गलं कुरुम् श्री स्वामिनः प्रातः काले दन्तधावनाञ्जकरीष्ये जतन्ते पुण्डरीकाक्ष नमस्ते श्री सुभावनः नमस्ते श्री ऋषिकेश महापुरुष पूर्वजा दन्तधावनाञ्च समर्पयामि स्नानं मापोः इष्टामयो भूस्तानतनं उज्जयदातनः महीरणाय चक्षुषे योः उत्तरमासात् तस्य वाः चेददातनः मुसतिः रणमात्रः तस्मादरङ्गमावः ओम यक्षक्षाय मदन्वदामं मापोः जनयदा आचरणाय शुद्धोदकस्नानां समर्पयामि स्नानानन्तरं शुद्धाजपनीयां समर्पयामि नमः ईश्वरीकं सर्वभूतानां तामिभूतये श्रियं दिव्या श्रीचन्दनान्दारयामि पुष्पाभरणानि च समर्पयामि मंगलविग्रहाय श्रीमते नारायणाय नमः तुलसीदले पुष्पय पूजयामि ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम गोदादेव्ये नमः अनन्ताय नमः गुरुडाय नमः विश्वक्षेणाय नमः श्रीप्राङ्कुशाय नमः श्रीमते रामानुजाय नमः श्रीमते नमः स्वाचार्येभ्यो नमः पूर्वाचार्येभ्यो नमः समस्त परिवाराय सर्वदिव्यमङ्गलविग्रहाय श्रीमते नारायणाय नमः धूपमाग्रापयामि गोहरतिं प्रतिभ्या वैश्रवणाय आत्मजिं कविं जनानामासन्नपात्रं जनयन्तदेवाः धूपमाग्रापयामि समस्त परिवाराय सर्वदिव्यमङ्गलविग्रहाय श्रीमते नारायणाय नमः नैवेद्यां समर्पयामि ॐ देव्यस्तादुतो बाहुभ्यां प्रभुष्णोस्ताभ्यां मातदेवं हम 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 मिदमिदमिदं नैवेद्यं प्रणसोऽहं प्राणाय स्वापानाय स्वां भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् नैवेद्यां समर्पयामि ॐ मस्तो वृक्षाल्यां समर्पयामि మంగళహారతి నీకే మా రంగని గోదమ్మ ముద్దుల మూటల తల్లి మా చల్లని గోదమ్మ చక్కని పలుకుల చిలకమ్మ మా చందనాల బొమ్మ అలకల కులుకుల సిరివే మా ఇలవేలుపువమ్మ శుభమంగళహారతి తల్లి పాత్రం శ్రీభక్తాదిరుణాన్నమం యతీంద్రప్రమణం వందే రమయా మాతరం మునిం లక్ష్మీనాథసమారంభాం నాదయామున మధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం యోని உங்கள் புழக்கடை தோட்டத்து வாவியுள் செங்கழு நீர்வாய் நெகிழ்ந்து ஆம்பல் வாய் கூம்பினகான் செங்கல் பொடிக்கூரை வெண்பல் தவத்தவர் தங்கள் திருக்கோயில் செங்கிடுவான் போதந்தார் எங்களை முன்னமெழுப்புவான் வாய் பேசும் நங்காய் எழுந்திராய் நானாதாய் நாவுடையாய் சங்கொடு சக்கரமேந்தும் தடக்கையன் பங்கஜக்கம் நானை பாடேலோரெம்பாவாய் சரணம்